अहम् रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुत विश्वदेवैः। अहम् मित्रावरुणोभा बिभर्म्यहमिन्द्राग्नी अहमश्विनोभा। अहम् सोममाहनसम् बिभर्म्यहम् त्वष्टारमुत पूषणम् भगम्। अहम् दधामि द्रविणम् हविष्मते सुप्राव्ये यजमानाय सुन्वते। अहम् राष्ट्री सङ्गमनी वसूनाम् चिकितुषी प्रथमा यज्ञियानाम्। ताम् मा देवा व्यदधुः पुरुत्रा भूरिस्थात्राम् भूर्या वेशयन्तीम्। मया सोमन्नमत्ति यो विपश्यति यः प्राणिति य ईम् शृणोत्युक्तम्। अमन्तवो मान्तौ पक्षियन्ति श्रुधिश्रुतश्रद्धिवन्ते वदामि। अहमेव स्वयमिदम् वदामि जुष्टम् देवेभिरुतमानुषेभिः। यम् कामयेतन्तमुग्रम् कृणोमि तम् ब्रह्माणम् तमृषिम् तम् सुमेधाम्। अहम् रुद्राय धनुरातनोमि ब्रह्मद्विषे शरवे हन्तवा उ। अहम् जनाय समद जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः। तामग्निवर्णान् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम्। दुर्गान् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वम् पारजानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा। पूश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय शंयोः। विश्वानिनो दुर्गः जातवेदः सिन्धुन्न नावादुरितातिपर्षि। अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्यभिता तनूनाम्। ऋतनाजितगुम् सहमानमुग्रमग्निगुम् हुवेम परमात् सधस्थात्। स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः। प्रत्नोषि कमीड्यो विश्वेश विश्वपरिरक्षक विश्वरूपा विश्वोदरा नमित विश्वमहाप्रतापा विश्वाक्ष विश्वमय श्रीकर विश्वसाक्षे श्रीस्वर्णशैल नृहरे बेळगाಯಿतेळु। विश्वेश विश्वपरिरक्षक विश्वरूपा विश्वोदरा नमित विश्वमहाप्रतापा विश्वाक्ष विश्वमय श्रीकर विश्वसाक्षे श्रीस्वर्णशैल नृहरी बेळगाಯಿतेळु। श्रीपद्मसम्भव सुपूजित पादपद्मा।